ब्राह्मणे स्मृतकम् हितम् येन देवा पवित्रेण आत्मानं वनदे तदा तेन सहस्रधारेण प्राजापत्यं पवित्रं जगोद्यामकं हिरण्मयं तेन ब्रह्मविदावजं बोधं ब्रह्मपणे महेन्द्रस्वनेति धामापनादो राजा प्रणुनाभिपुनाद वाजाद वेदामोर्जयन्त्यापुनादो भूर्भुवस्वः दच्छन्यो रावणीमहे गातुं यज्ञाजाः सुतिर्मानुषेभ्यः वो ध्वन्
भर्ण रजतस्रज चुन्द्रां हिरण्मयीं लक्ष्मीं जातवे आवह जात भेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देय कामश्वं वृषाणहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रमोदिनी प्रियं देवीं पह्वये जुषताम् स्मिताम् हिरण्यप्राकारमार्द्राञ्ज्वलन्तीम् तृप्तां तर्पयन्तीम् पद्मे स्थिताम् पद्मवन्नाम् तामिह पह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मी चन्द्रां वृणे आदित्यवर्णे तपसोधिजात वनस्पतिस्तव वृक्षाथ बिल्वः तस्य फलानि तपसानुदन्तु महया दरहयाजमा या लक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतास्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे पिपासामलाञ्ज्ये ीर्नाशयाम्यहम् प्रभूतिमसमृद्धिं च सर्वा निर्नत मे गृहाते गन्धद्वारान् दुराधर्षान् नित्यपुष्टां करीषिणी ईश्वरेकं सर्वभूतानाम् प्रामिह पह्वये श्रियं मनसः काममाकोतिं वाचः सत्यमशीमहि पशूनां नृपमन्नस्य महिश्रेयता भूतामये सम्भवकर्दम श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तो स्निग्धा मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदमावह आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदमावह आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभुतङ्गावदास्योऽश्वान् विन्देयं पुरुषाणहं पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमननगुणे त्वत्पादपद्मं मयि सन्निधत्स श्रिये निरीयाय श्रियं वयोजरितृभ्यो
दधाति श्रियं वसानामृतत्वमायं भवन्ति सत्यासामिथामितद्रो श्रिय एवैनन्दच्छ्रियामादधाति सन्ततमृजावशत्कृत्यं सन्दत्ये सन्धीयते प्रजया पशुभिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो प्रचोदयात् भूमिर्भूम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यदितेऽग्निमन्नादमन्नाद्यायादधे आयङ्गौ प्रश्निरक्रमेदसनन्मातरं पुनः पितरं च प्रयन्थ स्वः त्रिगुंसद्धामविराजति वाक्पदङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्च रतिरोचना यक्ष्यन्महिषः स्वः यत्त्वा क्रुद्धः परो वपमन्युना जदवत्या कल्पमग्ने तत् पुनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवी मनुदध्वते आदित्या विश्वे तद्देवावसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी भासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं च क्षुर्मणः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्याय द्रवते सावित्री हना देवी मह्यगे महोधरणि महो अव्यथिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसरिधिहायुमति जलशयनी श्रियन्धाराजा सत्यन्धो परिमेदिनी स्वपरिधत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नाधरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नाधरा प्रचोदयात् श्राणामृतस्य गोपा पुण्यामस्य उपसृणामि वाचम् महीं देवीं विष्णुपत्नीमजूर्यां प्रदेशे मे नागं हविषायजामः यथा विष्णुरुगाय विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् तच्छ्राणैति श्रव इच्छमाना पुण्यगश्लोकै यजमानाय कृण्वते ऋणाहि धृतवती सविधराधिपत्ये
पयस्वधिरन्धिराशानास्तु ध्रुवादिशां विष्णुपत्न्यघरास्येशानासहसोया मनोता बृहस्पतिर्मातरिस्वतभाय सन्दभानावत अभिनागृणन्त पृथिव्या अस्येषा जगतो विष्णुपत्नी मित्रस्य वरुणः न भवत्वर्यमा न इन्द्र बृहस्पतिः न विष्णुरुक्रमः नमः ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्म प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि सन्नामवतु तद्वक्तारमवतु अवतु मा अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः शन्न मित्रश्च वरुणः शन्न भव न इन्द्र बृहस्पतिः न विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशम् प्रथमवादिशम् सत्यमवादिशम् मामा भक्तारम् ॐ शान्ति शान्ति शान्तिः सहनावतु सहनौ भुनक्तु सह वीर्यङ्करभावहै तेजस्विनावधीतमस्तु मा विद्विषावहै निश्चान्तिः नमो वाचया च दिताया चानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपदिभ्यो मामृषयो मन्त्रकृतो मन्त्रपदय पराधर्माहमृषीन् मन्त्रकृतो मन्त्रपदीन् परादां वैश्वदेवीम् वाचमुद्यासकं शिवावदस्तान् जुष्टाम् देवेभ्यः शर्म मे द्योः शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापते भूतं वदिष्ये भुवनं वदिष्ये यशोवदिष्ये तपोवदिष्ये ब्रह्मवदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तृण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासम् प्राणापानो मृत्योर्मापादम् प्राणापानौ मामाहादिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदीन् देवेभ्य वाचमुद्यादगं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवावन्तु शोभायै पितरो नुमदन्तु ॐ शान्ति शान्ति शान्तिः
संयारावृणीमहे यज्ञपदये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्न अस्तद्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः शुन्नः वादः पवद मादरिष्व शन्नस्तपदुर्यः निशम्भवन्तो नश्च गोरात् शमुशानो यच्छतु शमाधित्य उदेतु नः नश्यन्तमाभवसमृढीकासरस्वती मा देव्यमचन्द्रशीडायैवास्त्वशिवास्त्वमत्वास्तु मन्दो भूयास्त्वमास्तोश्च भूयात् योऽस्मान् दृष्टियं च भयं द्विष्मः प्रतिष्ठादि प्रतिष्ठा मम प्रतिष्ठाया स्म य प्रतिष्ठ स भूया ज भज विष्म वातवाहि भेषजं विवातवाहि यद्रपः स्वगं हि विश्वानाधूतहीयसे विमौ वातौ वात आसिन्धरा परावतः रक्षं मे अन्यवादु परान्यवादु यद्रपः ददो वादते गृहे मृतस्य निधिरहितः ततो न देहि देवते ततो न देहि भेषज नमः आवाहवात आवातु भेषजम् हृदे प्रणायोगं श्रितारिषत् इन्द्रस्य गृहाधितं त्वा प्रपद्ये स गोस्वाश्वः सहयन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये शुभः प्रपद्ये भूर्भुवस्वः प्रपद्ये वायुं प्रपद्ये नार्ताम् देवतां प्रपद्येष्मानमाखणम् प्रपद्ये प्रजापतेर्ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षं मरुवन्दरं बृहदग्नय पद्मदाश्च जयः वादस्य स्वस्तिमान्दया स्वस्त्या स्वस्तिमानदानि प्राणापानौ मृत्योर्मापातं प्राणापानौ वामाहादिष्टं मयि मेधां मयि प्रजां मयि अग्निस्तेजा दधातु मयि मेधां मयीन्द्र इन्द्रियं दधातु मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु युभिरक्तुभिः परिपादमस्मरिष्टेभिरश्विना उभगेभिः मित्रावरुणो मामहन्तामदिति सिन्धुः पृथिवी
कयानश्चित्राभवदुते सदा वृधस्वखा कया शजिष्ठया वृतास्ता सत्यमदानाम् मगं हिष्टमत्सदन्धसः दृढाजिदार ृणाम भवास्योतिभि वयस्य वर्णा उपदे दुरिन्द्रम् नाधमाना अपध्वान्तमूर्णुहि पोर्ध्विजक्षर्मभक्त्यस्मान् निधयेव बद्धान् शन्ना देवीरभिश्चयाप भवन्द पीतये शय्योरभिस्रवन्तु नः ईशानावार्याणां क्षयन्ते चर्जनीना अपायाचामि भेषजं सुमित्राणाप ओषधजस्तन्दधर्मित्रा तस्मै भजादर्य द्वे द्वियं च भयं द्विष्मः अपोहिष्ठमय भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वशिवतमोरधस्तस्य भजयते हनः उषतीरिव मातरः स्वा अरङ्गमामवो यस्य क्षयाय जिन्वथ पृथिवीशान्तादाग्निनाशान्तादाभिशान्ताशु जगु शमयतु अन्तरिक्षगुंशान्तन्मेषान्तगुंशु जगुं शमयतु यौ शान्तासाधिशान्त मे शान्ताशुच मयतु पृथिवीशान्तिरन्तरिक्षगं द्विपदे चतुष्पदे जशान्तिं करोमि शान्तिर्मे अस्तु शान्तिः ये हस्रेश्चतुतिश्चतपमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानिम तिष्ठन्दमन तिष्ठन्दमागुश्रेश्चक्रे चतपमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि माम पाशुषुः दायुषा स्वायुषा दोषधीनागु रसेनात्पर्जन्यस्य युष्मेणोदस्थामवृतागु अनु देवहितं पुरस्ता चक्रमुच्चरते येम शरदशतं जीवेम शरदशतं नन्दाम शरदशतं मोदाम
शतं भवाम शरदः शतको शृणवाम शरदः शतं प्रभवाम शरदः शतमजितास्याम शरदः शतञ्ज्योक्ष सूर्यं दृशे यवुदगान् महतोन्नवा विभ्राजमानः शरीरस्य मध्यात् समावृषभलोहितः कः सूर्यो विपश्चि मनसा पुनात् ब्रह्मणश्चोतन्यधि ब्रह्मण आणीस्थो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मण मही धारितमेनेन महदन्तरिक्षं दिवं दाधार पृथिवी गुंसदेवां यदहं वेद तदहं धारयाणि मामद्वेदोऽधिविस्रजत् मेधामणिषे भाविषत भूतस्य भव्यस्य सर्वमयुरजानि सर्वमयुरजानि अभिर्गेर्भिर्यदतो न ओ नमाप्याय हरिवो वर्धमानः सदास्तभ्यमहि गोत्रारुजाति भोयिष्टभाज अजते श्याम ब्रह्म प्रवान्नो महासि ॐ शान्ति शान्ति शान्तिः क्षां व्याख्यास्यामः वर्णस्वरः मात्रा बलं समसन्दनः युक्तशिक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अथादस्सगं हिदायावुपनिषदं व्यामः अधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधि मह सगोहिता इत्याचक्षते अथाधिलोकं पृथिवी पूर्वरूपं योरुत्तररूपं आकाशसन्धिः इत्यधिलोकम् अथाधि ज्योतिष पूर्वरूपम् आदित्य उत्तररूपम् आपसन्धिः वैद्युतसन्धन यधि ज्योतिषम् अथाधि विद्या आचार्यः पूर्वरूपम् अन्देवास्योत्तररूपम् विद्यासन्धिः प्रवचनगुं सन्धन यधि विद्या अथाधि माता पूर्वरूपम् पितात्तररूपम् प्रजा सन्धिः प्रजननगुं सन्धन अधि प्रजम् अधाध्यात्मधराहनुः पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः जिह्वासन्दहन यध्यात्मम् इति महासगुंहिता एवमेता महासगुंहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नात्येन सुवर्ग्येण लोकेन यश्चन्दसा वृषभ विश्वरूपः छन्दोऽभ्याध्यवृतात् सम्बभूव समेन्द्र स्पृणत् अवृतस्य देवधारणो भूयासं शरीरं मे विचर्षन् वा मे मधुमत्तमा कर्णाभ्यां हरे
ब्रह्मण कोशो से मेधया विहितः श्रुतं मे वहन्ति वितन्वानाः वासागुंसिवमगावश्च अन्नपहने च सर्वदा ततो मे श्रियमावह रमशाम्बसभिस्सहस्वाः मायन्तो ब्रह्मचारिणः स्वाहा यशोजने धानि स्वाहा यानवासाने स्वाहा भग प्रविशानि स्वाहा भग प्रविश स्वाहा अस्मिन् सहस्रजाके भगाहन्द्वये मृजे स्वाहा यथा प्रवदयन्ति यथा वासा अहर्जरम् एवं मां ब्रह्मचारिणः भ्रातरायन्तो सर्वतः स्वाहा प्रतिवेदनि प्रमाभाहि प्रमा भुवस्व भरिति वा एतास्तिस्रव्या हृदयः वासामहत्महिताञ्चतुर्थे महाचमस्य प्रवेदयते मह इति ब्रह्माङ्गान्यन्या देवताः भुव इत्यन्तरिक्षम् भुव इत्यसौ लोकः मह इत्यादित्यः आदित्ये सर्वे लोकाः महीयन्ते भूरिदिवम् अग्निः भुव इति वायुः भवरित्यादित्यः मह इति चन्द्रमसा वाव सर्वाणि ज्योतिगुंषिमहीयन्ते भूरिति वार्चः भुव इति सामानि सुवरिति यजोगुंषि मह इति ब्रह्मणा वाव सर्वे वेदा महीयन्ते देवै प्राणः भव इत्यपहनः परि दिव्यानः मह इत्यन्न अन्नेन वाव सर्वे प्राणामहीयन्ते वावेताश्च तस्रश्च दुर्धा श्रव्याहृदयः वायो वेद वेद ब्रह्मा सर्वेऽस्मै देव बलिमावहन्ति सय एष अन्तर्हृदय आकाशः तस्मिन्नयं वरयो मनोमयः अमृत हिरण्मयः अन्तरेण तालुके एष स्तन इव अवलम्बते सेन्द्रयणिः त्रासौ के शान्तो विवर्तते शीर्षकपहले भूरित्यग्नौ प्रतिष्ठति भुवनिति वायो इत्यादित्ये मह इति ब्रह्मणे आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म आत्मा प्राणारामं मन आनन्दम् शान्तिसमृद्धममृतम् ते प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षन्द्योर्दिशान्तरदिशाः अग्निर्वायोरादित्यानक्
आप ओषधयो वनस्पतय आकाश आत्मा भूतम् अध्यात्मा व्यानपान उदान समानः स्नावास्थि मज्जाधिविधाजते तं वा इदगो सर्वम् वान्दे नैव स्पृणहति ते ओमिदि ब्रह्म ओमिदिदगं सर्वम् ओमित्येतदनुकृति हस्भवा अप्यो श्रावयेत्याश्रावयन्ति ओमिति सामानि ओगुंशामिति शस्त्राणि शगुंसन्ति प्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नः ब्रह्मोपाप्नवानिति ब्रह्मैवोपाप्नोति सत्यञ्जस्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च श्रमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रञ्च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषञ्च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च जनश्च स्वाध्याय प्रवचने च प्रजादिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचारथितरः तप इति तपो नित्यप्रवाध्याय प्रवचने एवेति न कोमोद्गल्यः धितपः अहं वृक्षस्य रेरिवा पृष्ठम् ध्वपवित्र वाजिनि वस्वृतमस्मि द्रविणगौ सर्वजतम् सुमेधा अमृतो क्षितः इति त्रिसङ्ग वेदान वचन वेदमनोच्याचार्योऽन्ते वासिन मनुषास्ति सत्यं वदा मञ्जर स्वाध्यायान्मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्तुम् माव्यवच्छेत्सि सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्यायान्न प्रमदितव्यम् पितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि यानि सेवितव्यानि इतराणि यान्यस्माकं सुचरितानि तानि त्वजपास्यानि इतराणि अस्मच्छेयागुंसो ब्राह्मण
यासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् भिजा देयम् भिजा देयम् अथ यदि ते कर्म विद्यावावृत्त विजगे एतत्र ब्राह्मणा समर्षिणः युक्ता युक्ता क्षाधर्मकामा स्युः यथा ते तत्र वर्तेरन् तत्र वर्तेथाः अदाप्याख्यादेश तत्र ब्राह्मणा समर्षिणः युक्ता अनुक्षा धर्मकामा स्युः यथा ते तेषु तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपास्यम् चन्नमित्रस्यं वरुणः न भवत्वर्यमा चन्न इन्द्र बृहस्पतिः न विष्णुरुक्रमः मम ब्रह्मणे देवायो त्वमेव प्रत्यक्षं ब्रह्मादि त्वमेव प्रत्यक्षं ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीद द्वक्तारमावीद आवीन्मावीद्वक् ॐ शान्ति शान्ति शान्तिः ब्रह्मविदा प्रोदिपरम् स्वदेशाभ्युक्ता सत्यं ज्ञानमनन्दं ब्रह्म यो वेदः परमे व्योमन् ष्णुते सर्वान् कामान् सः ब्रह्मणा विपश्चिते तस्मात्त्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्ने अभ्यः पृथिवी औषधयः भ्यान्नम् अन्नात् पुरुषः एष पुरुषोन्नपायः अस्येदमेव शिरः दक्षिणः पक्षः अयमुत्तर परमात्मा इदं वृक्षं प्रतिष्ठाप्येष श्लोको भवति अन्नात्वे प्रजाः प्रजायन्ते याः काश्च पृथिवी गुश्रिताः अथ अन्नेनैव जीव थैनदपि यन्त्यन्ततः अन्नकं हि येष्ठम् तस्मात् सर्वौषधमुच्यते आप्नुवन्ति अन्नं ब्रह्मोपासते अन्नकं हि भूतानां ये तस्मात् सर्वौषधमुच्यते अन्ना जायन्ते
तान्येन वर्धन्ते अत्यते त्रिजभूतहने तस्मादन्नन्तदुच्यत इति तस्मात्त्वा एतस्मादन्नरसमयात् अन्यान्तर आत्मा प्राणमयः तेनैज पूर्णः तस्य पुरुषविधतायं पुरुषविधः तस्य प्राण नो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवानुप्राणन्ति मनुष्याः वशवश्च ये प्राणाय भूतानाम् तस्मात् सर्वायुषमुच्यते सर्वमेव दायर्यन्ते ये प्राणं ब्रह्मोपासते प्राणाय भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्य शरीर आत्मा पूर्वस्य तस्मात् एतस्मात् प्राणमयात् अन्यान्तर आत्मा मनो यः तेनैष पूर्णः एष पुरुषविध एव तस्य पुरुषविधतायं पुरुषविधः तस्य यजुरेव चिरः दक्षिणः पक्षः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति ಕಮಲ ಮುಖ ನಮ್ಮ
Thank you.